नमस्कारः सर्वेभ्यः संस्कृतसप्ताहस्य हार्दाः शुभकामनाः। बान्धवाः भगिन्यश्च वयं सर्वे जानीमः 69-अधिक-90तमे वर्षे तात्कालिका भारतस्य प्रधानमंत्री महोदया मान्याः इंदिरा गांधी महोदया श्रावणपूर्णिमा दिने संस्कृतदिनम् इति उद्घोषितवती। तदा आरभ्य वयं संपूर्णदेशे संस्कृतदिनं तथा च संस्कृतसप्ताहस्य आचरणं कुर्मः। प्रायः श्रावणमासे एव पुराकाले वेद अध्ययनस्य आरम्भः भवति स्म। वेद अध्ययनस्य कालः श्रावणपूर्णिमातिथौ छात्राः उपाकर्मं कुर्वन् उपाकर्मं समाप्य वेद अध्ययनस्य आरम्भं कुर्वन्ति स्म। वेदाः तु संस्कृतेन, तदर्थं वेद अध्ययनं करणीयं नाम संस्कृत अध्ययनं करणीयं। संस्कृतस्य अध्ययनं करणीयम् इत्युक्ते भारतीय वाङ्मयं, भारतीय तत्त्वज्ञानं, भारतीय शास्त्रम् इत्येतेषां सर्वेषाम् अध्ययनं करणीयम्। एतत् भारतीय वाङ्मयं तु सर्वं निहितं कुत्र? संस्कृते। संस्कृते निहितम् इदं शास्त्रम् अध्ययनं कर्तुं छात्राः उपाकर्मं समाप्य अनुक्षणम् अध्ययनं कुर्वन्ति स्म। तस्मात् कारणात् संस्कृत अध्ययनस्य, संस्कृत पठनस्य आरम्भः इति वयं सर्वे जानीमः। संस्कृतदिने समाजे यस्मिन् दिने संस्कृतदिनं घोषितमस्ति तद्दिनं तु श्रावणपूर्णिमा दिनं। भारते सर्वत्र रक्षाबंधन इति उत्सवः क्रियते। रक्षाबंधनं नाम भगिनी भ्रातरम् आहूय तस्य हस्ते तस्मात् स्वस्य रक्षणं कर्तुम् एकं सूत्रम्, एकस्य सूत्रस्य बन्धनं करोति। उत्तरभारते तु रक्षाबन्धनोत्सवः महता प्रमाणेन जनाः कुर्वन्ति। तस्मात् श्रावणपूर्णिमातः दिनत्रयं पूर्वं, श्रावणपूर्णिमा अनन्तरं दिनत्रयं संस्कृतसप्ताहस्य आचरणं समाजे भवति। संस्कृतं केवलं छात्राणां वा न, संस्कृतं सर्वेषां। संस्कृतं केवलं पंडितानां वा न, संस्कृतं सर्वेषां। संस्कृतं बैलगाड़ी जमाना वा न, संस्कृतं यद्यपि अत्यंत प्राचीनं परन्तु अर्वाचीनमपि अस्ति। तस्मात् सर्वैः संस्कृतं पठनीयमेव। संस्कृतं यदि वयं पठामः तदा एव भारतं परं वैभवं प्राप्नोति। कारणं
आधुनिकी शिक्षायाम् अध्ययनं किमर्थं तु केवलं वृत्तिः निमित्तं वृत्तिः आवश्यकी तदर्थम् अध्ययनं परन्तु वयं जानीमः भारतस्य वेदेषु एकं वाक्यम् उपनिषदि अस्ति तत् सा विद्या या विमुक्तये विद्या का या मुक्ति पथम नयति यस्याः अध्ययनात् यस्याः कारणात् मनुष्यः मुक्तिं प्रति गच्छति सा विद्या आधुनिकी या शिक्षा अस्ति सा तु अविद्या प्रमाणपत्रियं विद्या सा अविद्या उच्यते विद्या का सा विमुक्तये या मुक्तिं कारयति विद्या कुत्र अस्ति ज्ञानस्य भण्डारः कुत्र अस्ति ज्ञानभण्डारं तु संस्कृते अस्ति जनाः वदन्ति भारतस्य प्रतिष्ठा द्वे संस्कृतं संस्कृतिस्तथा संस्कृतम् इति पदेव अर्थः निहितं सम्यक् कृतम् इति संस्कृतं सम्यक् कृतम् इति संस्कृतम् एषा भाषा अतीव सरला परन्तु सामान्यजनानां मनसि का धारणा संस्कृतम् अत्यन्तं कठिनं संस्कृतं क्लिष्टं संस्कृतं तु विद्वांसानाम् एव भाषा संस्कृतं तु कर्मकाण्डस्य एव भाषा परन्तु मित्राणि वदन्तु संस्कृते किं नास्ति योगस्य भाषा संस्कृतम् आयुर्वेदस्य भाषा संस्कृतं वयं जानीमः सम्पूर्णविश्वे भारतस्य वर्तमान प्रधानमंत्री महोदयानां कारणात् योगस्य अत्यन्त प्रचारः चलति आयुर्वेदस्य अपि प्रचारः चलति योगस्य तु अस्माकं प्रधानमंत्री महोदयानां कारणात् विश्वे संस्कृतदिनस्य योगदिनस्य आचरणं भवति योगदिनं योगस्य का भाषा पतञ्जलेः सूत्रमस्ति पतञ्जलि नाम संस्कृतवैयाकरणः पतञ्जलेः रचितं यद् अस्ति तद् योगशास्त्रं योगशास्त्रं नाम किं केवलम् आसनानि एव न योगस्य अष्टाङ्गाः तेन उक्ताः सन्ति यदा वयं योगस्य ज्ञानं प्राप्तुम् इच्छामः तर्हि अस्माकं कृते संस्कृतं तु अनिवार्यम् आयुर्वेदस्य का भाषा अत्यन्तं प्राचीनतमं शास्त्रम् इदम् आयुर्वेदः मित्राणि वयं सर्वे जानीमः वर्षद्वयात् पूर्वं सम्पूर्णविश्वे कोरोना इति रोगकारणात् अत्यन्ता कठिना परिस्थितिः निर्मिता सम्पूर्णविश्वे हाहाकारः आसीत् तेषु दिनेषु भारते तु तस्य औषधं किं स्वीकरणीयम् इति यदा चिन्तनस्य आरम्भः जातः तत्र आयुर्वेदमाध्यमेन क्वाथरूपेण एकं लघु पुटिका दत्ता सर्वकारेण सा पुटिका दत्ता प्रतिदिनं जना गृहे प्रातः रात्रौ क्वाथं निर्मीय पिबन्ति स्म तस्मात् ते रोगात् किञ्चित् दूरे आसन् आयुर्वेदस्य महत्त्वं
केवलं भारतमेव न संपूर्ण विश्वे जातं। तेषु कोरोना काल समये एव तस्मिन्नेव कोरोना काल समये एव भारतात् एतत् कथम् अपि भारतद्वारा प्रेषितं। नाम आयुर्वेदस्य यदि अध्ययनं करणीयम् अस्माभिः तर्हि आयुर्वेदस्य मूलं तु संस्कृते अस्ति। संस्कृतं यदि वयम् अध्ययनं कुर्मः चेत् वयम् आयुर्वेदस्य ज्ञानं सम्यक् रूपेण स्वीकर्तुं शक्नुमः। वयं योगस्य ज्ञानं सम्यक् रूपेण स्वीकर्तुं शक्नुमः। अस्माकं साम्प्रतं या शल्यचिकित्सा भवति, पुराकाले कथं शल्यक्रिया भवति स्म। रणक्षेत्रे बहवः सैनिकाः ते पतिता भवन्ति स्म, ते रुग्णाः भवन्ति स्म। तेषां चिकित्सा कथं भवति स्म। अस्माकं भारतीय आयुर्वेद पद्धतिः या अस्ति तया पद्धत्या एव सर्वेषाम् आदौ कष्टानां निवारणं भवति स्म, तेषां चिकित्सा भवति स्म। वयं जानीमः सुश्रुतचिकित्सा शल्यक्रिया विषये। भारतीय कला अस्ति, भारतीय नाट्यकला अस्ति, भारतीयं सङ्गीतम् अस्ति, भारतीयं किं नास्ति संस्कृते। संस्कृतस्य यदि वयम् अध्ययनं कुर्मः चेत् प्रायः अहं चिन्तयामि जीवनस्य कस्मिन्नपि क्षेत्रे वयं गत्वा तस्मिन् क्षेत्रे अग्रे गन्तुं शक्नुमः, विजयं प्राप्तुं शक्नुमः। जनाः वदन्ति संस्कृतं तु अत्यन्तं कठिनं, परन्तु न, संस्कृतभाषा अतीव सरला भाषा। एकं गीतमपि अस्ति खलु, संस्कृतभाषा नैव क्लिष्टा न च कठिना। आदौ यदा वयं सम्भाषणस्य आरम्भं कुर्मः तदा वयम् अस्माकं या मातृभाषा अस्ति तां मातृभाषामपि वयं सम्यक् रूपेण प्रथमदिनतः एव वदामः वा? तत्तु न। तर्हि किं संस्कृतभाषा कठिना नास्ति। अस्माकं जीवने वयम् अस्माकं या मातृभाषा भवति तां मातृभाषाम् आरम्भदिनेषु तु वयं सम्यक् रूपेण न वदामः, मन्दं मन्दं भाषा आगच्छति। तथैव अस्माकं भारतीयानां सर्वेषां DNA मध्ये संस्कृतमस्ति इति मम चिन्तनं। कारणं किम्? अस्माकं नाम भवति यथा प्रमोदः। कः अर्थः? प्रकर्षेण मोदते इति प्रमोदः। उत्साहः, आनन्दः इति तस्य अर्थः। भारतीयानां सर्वेषां नामानि भवन्ति। इतोपि वदामि, वयं जनगण मन अधिनायक जयः इति वदामः। कया भाषया अस्ति? बहूनां मनसि भवति इदं तु संस्कृतेन अस्ति, परन्तु न, तत्तु बाङ्ग्लाभाषी अस्ति। परन्तु संस्कृतनिष्ठ बाङ्ग्ला कारणात् वयं सर्वे तस्य अर्थं ज्ञातुं शक्नुमः। वयं वन्दे मातरं गीतं गायामः। सामान्यजनानां पुरतः यदि विषयस्य उपस्थापनं भवति, वन्दे मातरं कया भाषया? जनाः वदन्ति महोदय एतत् गीतं तु संस्कृतेन अस्ति। परन्तु मित्राणि, आनन्दमठ इति उपन्यासः, सः उपन्यासः बाङ्ग्लाभाषी अस्ति। बाङ्ग्लाभाषया सह उपन्यासः। तस्मात् उपन्यासात् वन्दे मातरं स्वीकृतं। तर्हि वदन्तु। परन्तु तथापि वयं वन्दे मातरम् इत्यस्य अर्थं जानीमः। किमर्थं? कारणं वयं सर्वे संस्कृतं जानीमः एव।
किंचित प्रयत्नः अस्माभिः करणीयः। इदं अस्मिन् संस्कृतसप्ताहात् वयं सर्वे सङ्कल्पं स्वीकुर्मः। अहमपि अस्मि। वयं सर्वे मिलित्वा सङ्कल्पं स्वीकुर्मः। कः सङ्कल्पः? अहं मम या मातृभाषा अस्ति अथवा या मम प्रादेशिकी भाषा अस्ति तां भाषां अहं शुद्धतया वदिष्यामि। उदाहरणार्थ हिंदी भाषी प्रदेशे वयं भवामः, परंतु अस्माकं व्यवहारे कथं भवति? तारीख क्या है, अगर, मगर, सफर, इंतजार, औरत, आदमी, किताब, जमीन, एतानि सर्वाणि पदानि तु भारतीय भाषायाः न सन्ति। अगर इति स्थाने कस्य शब्दस्य प्रयोगः भवति? यदि संस्कृते अपि अस्ति, हिंदी भाषया अपि अस्ति। किताब इति पदस्य प्रयोगः भवति। किताब तस्य हिंदी शब्दः कः? पुस्तक। संस्कृते अपि पुस्तकम् इति अस्ति। औरत वदामः, औरत निमित्तं कः शब्दः? महिला। संस्कृते अपि महिला शब्दमस्ति। दरवाजा इति वदामः, हिंदी भाषया कः शब्दः? हिंदी भाषायां कः शब्दः? द्वार। द्वारम् इति संस्कृते अस्ति। तारीख इति पदं वदामः, तारीख निमित्तं कः शब्दः? हिंदी भाषायां दिनाङ्कः। संस्कृते अपि अस्ति। नाम वयं सर्वे संस्कृतं जानीमः। कारणं भारतीयाः भाषाः सन्ति, तासां भाषाणां रक्षणार्थम् अस्माभिः संस्कृतस्य अध्ययनं, संस्कृतस्य विषये ज्ञानम् अनिवार्यमस्ति। बान्धवाः भगिन्याश्च, यदि वयं संस्कृतं न पठिष्यामः, संस्कृतस्य अध्ययनं न करिष्यामः, 50-100 अस्माकं या मातृभाषा अस्ति, अस्माकं या प्रादेशिकी भाषा अस्ति, सा भाषा समाप्ता भविष्यति। वयं जानीमः, मध्यप्रदेशराज्ये धारजनपदस्य राजा भोजः, स अतीव स्नेही, सः प्रजाहितकारी राजा। प्रतिदिनं भ्रमणार्थं गच्छति स्म। तदा कश्चन जनजातीय बन्धु काष्ठस्य एकं भारं स्वीकृत्य नगरं प्रति आगच्छन् आसीत्। तदा राजा भोज तं प्रश्नं कृतवान्, हे भो, कथं भारं बाधति? एनं प्रश्नं श्रुत्वा सः काष्ठकारः यः भारः आसीत् तं क्षिप्तवान्। अनुक्षणं स राजानम् उक्तवान्, राजा, यथा बाधते राजन् तथा भारं न बाधते। किमर्थं? राजा बाधति इति तिङन्तप्रयोगस्य प्रयोगं कृतवान्। व्याकरणे सः दोषं कृतवान्। यः लकडहारा काष्ठं स्वीकृत्य विक्रयणं कृत्वा स्वस्य उदरपोषणं करोति स्म, तादृशः जनः अपि व्याकरणस्य सम्यक् अध्ययनं कृतवान् आसीत् वा? स पाठशालां न गतवान् आसीत्। अस्माकं भाषा एव संस्कृतम् आसीत्, अस्माकं सम्प्रेषणस्य भाषा एव संस्कृतम् आसीत्। राजा दोषं कृतवान्, बाधति पदस्य प्रयोगं कृतवान्। वास्तविकतया राजा महोदयेन तत्र बाधते इति पदस्य प्रयोगः करणीयः आसीत्, परन्तु तेन अशुद्धप्रयोगः कृतवान्, दोषयुक्तप्रयोगः कृतवान्। मित्राणि, चिन्तयन्तु, संस्कृतस्य विषये, संस्कृतस्य महत्त्वविषये भवन्तः सर्वे अवगच्छन्तु। अस्मिन् समये संपूर्ण विश्वस्य आवश्यकता अस्ति संस्कृतस्य प्रचारः।
संस्कृते विद्यमानं यद् ज्ञानमस्ति तस्य प्रचारः। बहव्यः संस्थाः संस्कृतकार्याणि कुर्वत्यः सन्ति। सर्वकारः अपि संस्कृतविषये चिन्तनं कुर्वन् अस्ति, कार्यमपि कुर्वन् अस्ति। संस्कृतसप्ताहस्य अस्मिन् अवसरे अस्माभिः सर्वैः अपि कश्चन सङ्कल्पः स्वीकरणीयः। तन्नाम वयं सर्वे संस्कृतं पठिष्यामः, वयं मिलित्वा संस्कृतस्य अध्ययनं कुर्मः, संस्कृतं पठामः च। कारणम् अस्माकं सर्वेषां लक्ष्यं भवेत् पाठयेम संस्कृतं जगति सर्वमानवान्। जगति ये केऽपि सन्ति सर्वेभ्यः अस्माकं संस्कृतं पाठनीयमस्ति। वयम् इदानीं 75तम स्वतन्त्रतायाः अमृतमहोत्सववर्षः अस्ति। अस्माकं लक्ष्यमस्ति पाठयेम संस्कृतं जगति सर्वमानवान्। अस्माकं सर्वेषां ध्येयम् अपि आवश्यकम्। अस्माकं देशे सम्प्रति स्वतन्त्रतायाः अमृतमहोत्सवः प्रचलति। वयं सर्वे सहभागिनः स्मः। स्वस्य गृहे तिरङ्गा ध्वजम् अपि वयं स्थापयामः। अस्माकं सर्वेषाम् एकमेव सङ्कल्पः भवतु, मातृभूमिभारतं, मातृभाषा संस्कृतं। जयतु संस्कृतं, जयतु भारतं। सर्वेभ्यः पुनश्च एकवारं संस्कृतसप्ताहस्य हार्दिकशुभकामनाः। जयतु भारतं, जयतु संस्कृतं, जयतु संस्कृतं।